ಶ್ರೀ ಬಾರಾಹಿ ತ್ರಿಶಟ್ಟಿ ಸ್ತೋತ್ರ ಅನ್ನೆಯ ಮುನ್ನೂರು ನಾಮಗಳು ಶ್ರೀ ಬಾರಾಹೇ ನಮಃ ಬಾಮನ್ ಏ ನಮಕ ಭಮಾ ೇ ನಮಕ ಬಗಳೇ ನಮಗ ಭಾಗವ್ಯೆ ನಮಗ ವಾಚವೇ ನಮಕ ಬೈದೇ ಹಿ ನಮಗ ಬಿನಸುಬೇ ನಮಗ ಭರದಾ ವಿಷ್ಣು ಬಲ್ಲಭಾ ಏ

नमः गुरुकुलायै नमः कलावत्यै नमः याज्ञायै नमः आग्नये नमः धराय नमः धन्याय नमः धारिण्यै नमः ध्यानिन्यै नमः ध्रुवायै नमः दृप्तायै नमः दाक्षायै नमः जयायै नमः दुष्ट्यायै नमः शक्त्यै नमः समेताये नमः तपस्विन्ै नमः वेदायै नमः कृत्यै नमः कान्ताय नमः स्वाहायै नमः शान्तये नमः क्षमायै नमः रम्यायै नमः लज्जाये नमः मत्यै नमः शमृत्यै नमः नेत्रायै नमः

होषण्यै नमः होंशं युक्ताय नमः गणायै नमः अग्नाय नमः दुर्धराय नमः कोणयुक्तादरायै नमः बालाशिन्यै नमः पूर्वायै नमः व्यान्याय नमः वैरुत्यै नमः वायव्यै नमः

ಭೂಮಿ ನಮಗೆ ಹೈಮ್ಯಾ ನಮಕ ಶಿ ನಮಕ ಶಿ ನಮಕ ದ್ಯಮ ದೀಪ್ತೈ ನಮಕ ದ್ರವ್ಯೈ ನಮಗೆ ತ್ರೈತ್ಯೈ ನಮ ತ್ರಯ ನಮಕ ಧೀರೈ ನಮಗೆ ಕಲಾಯ ನಮ ಅವ್ಯಾ ನಮಃ ಋಗ್ರೂ ನಮಕ ಯಜು ನಮ ಸಾಮೂಪಾಯ ನಮಃ ಪರಾಯೈ ನಮಃ ಯೈ ನಮಃ ಉತ್ಪಾರಾ ನಮಃ ಗದಾಧಾರಿಣ್ಯೈ ನಮಃ ರಸ कदारिन्ये <Sessizukadarin> नमः पापहारिन्ये नमः यशादारिन्यै नमः सूलधारिन्ये नमः चक्रधारिन्यै नमः सृष्टिदारिन्ये नमः जरात्यै नमः युवत्यै नमः

मञ्जते नमः मृत्युञ्जयाय यै नमः अमलायै नमः माक्षलायै नमः मानाभायै नमः मूलाये नमः महालक्ष्याय नमः ಮೃಗಾಂಗಕ್ಯೈ ನಮಕ ಮದ್ಗಲಾಕ್ಷ್ಯೈ ನಮಕ ಮೇನಕಾ ನಮಃ ಶಾಯಾಕಾವ್ಯೈ ನಮಕ ಮಹರ್ತಿ ನಮಕ ಮೋಕ್ಷಾಹ ನಮಃ ಮೋಹಭ ನಮಃ ಮುಷವಾಹ ನಮಃ ಮಾಲ್ತಾ ಯೈ ನಮಕ ಮೃತ್ಯುಭಾ ಯಮಕ ಮಾಲವಾಹ ನಮಕ ಸಿಬಾ ನಮಕ ವ್ಯಾಪ ನಮಕ कुशाननायै नमः महिषासनायै नमक मृगुखनायै नमः कृतोन्यायै नमः दुन्यै नमः दारिण्यै नमः केतवे नमः दारित्रप्यै नमः धावन्यै नमः दावायै नमः धर्मस्वानायै नमः दानकादायै नमः ध्यानकारायै नमः धनकदक्तायै नमः दान्य यै नमः दानारिताय नमः पापनासिन्यै नमः दोष नमः

शवाश्यायै नमः गर्भिजयप्रकाशायै नमः हता ये नमः रक्ष्यायै नमः ये नमः सराश्यै नमः रुद्रपण्यै नमः

प्रदाक्षिणायै नमः प्रवचनायै नमः शास्त्रायै नमः शार्तव्यै नमः जगदारण्यै नमः योद्याशायै नमः ज्ञापत्यै नमः सौरभ्यै नमः गुब्जायै नमः वक्रतुण्टायै नमः भदोक्यदायै नमः शङ्क्रपीता नमः वेदभेद्यायै नमः शङ्किन्यै नमः हेलोदिकायै नमः ध्यानानतिहायै नमः अभारक्षैत्यायै नमः ऋत्युरूपायै नमः त्रिभक्षतायै नमः रूपायै नमः बगुरूपायै नमः नानारूपायै नमः नातानायै नमः विशाखपतये नमः वृक्षरूपायै नमः विशेष्यै नमः वृषभार्यायै नमः विश्येयाय नमः विषावत्यायै नमः वृषभार्भायै नमः वृषभह्रुत्यै नमः कोटान्तिन्यै नमः नागसूद्यायै नमः षष्ट्यप्ताहायै नमः परमात्मिकायै नमः दुराभाषामः नमः यै नमः देव्यै नमः दुराभाष्यायै नमः दुरारिहिन्यै नमः दुःखायै नमः रतायै नमः